अथ द्वितीयः सर्गः तौ तु दृष्ट्वा महात्मानौ भ्रातरौ रामलक्ष्मणौ बरायुधरौ वीरौ सुग्रीवः शङ्कितोऽभवत् उद्विग्नहृदयः दिशः समवलोकयन् न व्यतिष्ठत कस्मिंश्चिद्देशे वानरपुङ्गवः नैव चक्रे मनस्थातु वीक्ष्यमाणौ महाबलौ कपेः परमभीतस्य चित्तम् व्यसससादः चिन्तयित्वा स धर्मात्मा विमृश्य गुरुलाघवम् सुग्रीवः परमोद्विग्नः सर्वैस्तैर्वानरैः सह ततः सचिवेभ्यस्तु सुग्रीवः प्लवगाधिपः शशंसपरमोद्विग्नः पश्यन्तस्तौ रामलक्ष्मणौ एतौ वनमिदम् दुर्गम् बालिप्रणिहितौ ध्रुवम् छद्मनाचीरवसनौ प्रचरन्ताभिहागतौ ततः सुग्रीवसचिवा दृष्ट्वा परमधन्विनौ जग्मुर्गिरितटात्तस्मादन्यच्छिखिरमुच्छिखिरमुत्तमम् ततः सुग्रीव सुग्रीवसचिवा दृष्ट्वा परमधन्विनौ जगमुर्गिरितटात्तस्मादन्यच्छिखरमुत्तमम् ते क्षिप्रमभिगम्याथ यूथपायूथपर्शवम् हरयो वानरश्रेष्ठं परिवार्योपतस्थिरे एकमेकायनगताः प्लवमाना गिरेर्गिरिं प्रकम्पयन्तो वेगेन गिरीणां शिखराणि च ततः शाखामृगाः सर्वे प्लवमाना महाबलाः बभञ्जुश्च नगांस्तत्र पुष्पिताम् दुर्गमाश्रितान् आप्लवन्तो हरिवराः सर्वतस्तम् महागिरिम् मृगमार्जारशार्दूलान्स्त्रासयन्तो ययुस्तदा ततः सुग्रीवसचिवाः पर्वतेन्द्रे समाहिताः संगम्य कपी मुख्यना सर्वे प्राणजलया स्थिता ततस्तु स्तुभ्यसंत्रस्तां बालीकल्विशं संकीतम् वाच हनुमान बाक्यम् सुग्रीवम् बाक्यको विदा संब्रमस्त्यज्यता मेषा सर्वैर महान् मलायोयम गिरिबरो भय ने बालिन यस्माुद्विग्नचेता दुरीपुव तम क्रूर दर्शन क्रूर नेह पश्या बािनम यस्तव भयम सौम्यम पूर्वजात्पकर्म स दुष्टात्मा नते पश्याम्यहं भयं अहो शाखा मृगत्वन्दे व्यक्तमेव प्लवंगम लघुचित्ततयात्मानं नस्थापयसि यो मतौ बुद्धि विज्ञान संपन्न इङ्गितैहि सर्वमाचर नय्य बुद्धिं गतो राजा सर्वभूतानि शास्तिहि सुग्रीवस्तु शुभम् वाक्यम् श्रुत्वा सर्वम् हनुमतः ततः शुभतरम् वाक्यम् हनुमन्तमुवाच विशालाक्षौ शरचापासिधारिणौ कस्य न स्याद्भयम् दृष्ट्वा ह्येतौ सुरसुतोपमौ बालिप्रणिहिताबेव शङ्केऽहम् पुरुषोत्तमौ राजानो बहुमित्राश्च विश्वासो नात्र हि क्षमः अरयश्च मनुष्येण विज्ञेयाश्चद्मचारिणा विश्वस्तानामविश्वस्ताश्चिद्रेषु प्रहरन्त्यपि कृत्येषु बाली मेधावी राजानो बहुदर्शिनः भवन्ति परहन्तारस्ते ज्ञेयाः प्राकृतैर्नरैः तौ त्वया प्राकृतेनेव गत्वा ज्ञेयौ प्लवङ्गम इङ्गितानाम् प्रकारैश्च रूपव्याभाषणेन च लक्ष्यस्वातयोर्भाव प्रहृष्टमनसौ यदि रिङ्गितैश्च पुनः पुनः ममैवाभिमुखम् स्थित्वा पृच्छ हरिपुङ्गव प्रयोजनम् प्रवेशस्य वनस्यास्य धनुर्धरो शुद्धात्मानौ यदि त्वेतौ जानीहि त्वम् प्लवङ्गम व्याभाषितैर्वा रूपैर्वा विद्येया दुष्टतानयोः इत्येवम् कपिराजेन सन्दिष्टो मारुतात्मजः चकारगमने बुद्धिम् यत्र तौ रामलक्ष्मणौ तथेति सम्पूज्य वचस्तु तस्य कपिः सुभीतस्य दुरासदस्य महानुभावो हनुमान्ययौ तदा स यत्र रामोऽतिबी सलक्ष्मणः तथेति सम्पूज्य वचस्तु तस्य कपिसुभीतस्य दुरासदस्य महानुभावो हनुमान्ययौ तदा स यत्र रामोऽतिबी सलक्ष्मणः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे द्वितीयः सर्गः